भाषाभ्यासः शीघ्रं भवति। भवन्तः सावधानेन कथां शृण्वन्तु। एकः काकः अस्ति। सः काकः तृषितः अस्ति। तस्य बहु पिपासा भवति। जलं पातव्यम् इति इच्छा भवति। काकः जलस्य अन्वेषणं करोति। अत्र पश्यति, तत्र पश्यति, सर्वत्र पश्यति, कुत्रापि जलं नास्ति। काकः अग्रे अग्रे गच्छति। दूरे एकं घटं पश्यति। काकस्य बहु सन्तोषः भवति। सः घटस्य समीपं गच्छति। घटस्य उपरि उपविशति, पश्यति। घटे जलम् अस्ति, किन्तु स्वल्पं जलम् अस्ति। काकः जलं पातुं न शक्नोति। किं करोमि इति चिन्तयति। सः काकः बुद्धिमान् अस्ति। सः अन्यत्र गच्छति, शिलाखण्डम् आनयति, घटे पूरयति। पुनः गच्छति, शिलाखण्डम् आनयति, पूरयति। एवमेव बहुवारं करोति। जलम् उपरि उपरि आगच्छति। जलं बहिः आगच्छति। काकस्य बहु सन्तोषः भवति। सः जलं पिबति, आनन्देन जलं पिबति, अनन्तरं ततः दूरं गच्छति।